करालं विकृताननं घोरवपुस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशं कङ्कालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्ते शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कङ्कालमालाभरणं करालं विकृताननं घोरवपुस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशम् कङ्कालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुम् भैरवमीडे भवबन्धमुक्ते शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कङ्कालमालाभरणं करालं विकृताननं घोरवपुस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशं कङ्कालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्ते शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कङ्कालमालाभरणं करालं विकृताननं घोरवपुस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशम् कङ्कालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुम् भैरवमीडे भवबन्धमुक्ते शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं
वा जायते क्वचित् कङ्कालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशं कङ्कालहस्तं करुणानिधानं कालान्तकङ्कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्तै शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कङ्कालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशम् कङ्कालहस्तं करुणानिधानं कालान्तकङ्कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्ते शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कङ्कालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशं कङ्कालहस्तं करुणानिधानं कालान्तकङ्कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्तै शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कङ्कालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशम् कङ्कालहस्तं करुणानिधानं कालान्तकङ्कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्ते शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः
तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कंकालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशं कंकालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्तै शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कंकालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशम् कंकालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुम् भैरवमीडे भवबन्धमुक्ते शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कंकालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशं कंकालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्तै शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः न तस्य दुःखं दारिद्र्यं भयं वा जायते क्वचित् कंकालमालाभरणं करालं विकृताननं घोरवपुःस्वरूपम् भैरवमम्बुजनेत्रमीडे शिवं श्मशानालयवासिनं तम् डमरुध्वनिनूपुरनादयुक्तं कपालपात्रं करपद्मधारम् भैरवमुग्रं त्रिनयनं शिवं नमामि प्रलयानलाभम् श्मशानभूमौ विचरन्तमीशं दिगम्बरं भस्मविभूषिताङ्गं भैरवमाद्यं सकलाधिनाथं नमामि देवं भवभीतिनाशम् कंकालहस्तं करुणानिधानं कालान्तकं कालभयं निहन्तुं भैरवमीडे भवबन्धमुक्तै शिवं परं सर्वगतं पुराणम् यः पठेत् स्तोत्रमिदं नरो भैरवस्य महात्मनः
तस्य दुःखं